तत्रापि संस्कृतवाग्वर्धनार्थं कार्यागारमेकं प्रचलति। तत्र कार्यकर्तारः अस्माकमेव शिष्याः सेवकाः इति श्रुत्वा महान् आनन्दस्य समजनि। अधुनातनजगति वैदिकसंस्कृतिः क्षीयमाणा वर्तते, वैदिकपरम्परा क्षीयमाणा वर्तते, वैदिकानां संख्या क्षीयमाणा वर्तते, वैदिकत्वमपि क्षीयमाणं वर्तते, वैदिकेषु ज्ञानमपि क्षीयमाणं वर्तते। एतस्य सर्वस्य वर्धनम् आवश्यकम्, अत्यावश्यकम्। तदर्थं संस्कृतज्ञानम् अत्यन्तम् आवश्यकम्। संस्कृतं तु महत्तमं साधनं संस्कृतिज्ञाने कर्मज्ञाने च। संस्कृतिज्ञानं विना कर्मज्ञानं विना यत्किमपि क्रियते कार्यते वैदिकैः तत्सर्वम् अफलम् असत्फलं च। अतः वैदिकाः स्वकीयवैदिकत्ववृद्धये संस्कृतभाषां जानीयुः, एवं ज्योतिषमपि जानीयुः। एतत् वरम् अस्माकं संस्कृतेः कृते, अस्माकं परम्परायाः कृते, अस्मद्देशस्य कृते च। तदर्थं यो प्रयत्नः प्रचलति कार्यागाररूपेण तत्र अस्माकं नितराम् आशीर्वादाः वर्तन्ते। अस्मिन् कार्यागारे ये कार्यकर्तारः, ये च वैदिकाः भागं वहन्तः सन्ति, ते सर्वे गुरुकृपाभाजः, श्रीरामकृपाभाजश्च। हरे राम।